शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य त्रिरदवक्त्राद्या पारिषद्या परिषतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं
सशं ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधश्च कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः अजः सर्वेश्वरः सिद्धः सिद्धः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्व न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः आहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वसृट्विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुज्जह्नु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च
एकमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकस्तवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमाशून्यो घृतासीरचलश्चलः अमानीमानदो मान्यो
गो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनः समृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्म
श्रीवेङ्कटेशसहस्रनामस्तोत्रम्। श्रीवसिष्ठ उवाच भगवन्तेन विधिना नामभिर्वेङ्कटेश्वरम् पूजयामास तं देवं ब्रह्मा तु कमलैः शुभैः। पृच्छामि तानि नामानि गुणयोगपराणि किम् मुख्यवृत्तीनि किं ब्रूहि लक्षकाण्यथवा हरेः। नारद उवाच नामान्यनन्तानि हरे गुणयोगानि कानिचित् मुख्यवृत्तीनि चान्यानि लक्षकाण्यपराणि च। परमार्थैः सर्वशक्तैरेको ज्ञेयः परः पुमान् आदिमध्यान्तरहितः स्वव्यक्तोऽनन्तरोपभृत्। चन्द्रार्कवह्निवाव्याद्या ग्रहक्षाणि नभोदिशः अन्वयव्यतिरेकाभ्यां सन्ति नो सन्ति यन्मतेः। तस्य देवस्य नाम्नां हि पारं गन्तुं हि कक्षमः तथापि चाभिधानानि वेङ्कटेशस्य कानिचित्। ब्रह्मगीतानि पुण्यानि तानि वक्ष्यामि सुव्रत यदुच्चारणमात्रेण विमुक्ताशुः परं व्रजेत्। वेङ्कटेशस्य नाम्नां हि सहस्रस्य ऋषिर्विधिः छन्दोऽनुष्टुप् तथा देवः श्रीवत्साङ्को रमापतिः। बीजभूतस्तथोङ्कारो ह्रीं क्लीं शक्तिश्च कीलकम् ॐ नमो वेङ्कटेशायेत्यादिर्मन्त्रोऽत्र कथ्यते। ब्रह्माण्डगर्भः कवचमस्त्रं चक्रगदाधरः विनियोगोऽभीष्टसिद्धौ हृदयं सामगायनः। अस्य श्रीवेङ्कटेशसहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीवत्साङ्को रमापतिर्देवता। ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं ब्रह्माण्डगर्भ इति कवचम् चक्रगदाधर इत्यस्त्रम् सामगानमिति हृदयम्। ॐ नमो वेङ्कटेशायेत्यादिर्मन्त्र श्रीवेङ्कटेशप्रीत्यर्थे जपे विनियोगः। ध्यानम् भास्वच्चन्द्रमसौ यदीयनयने भार्या यदीया रमा यस्मात् विश्वसृडप्यभूत्यमिकुलं यद्ध्यानयुक्तं सदा। नाथो यो जगतां नगेन्द्रदुहितुर्नाथोऽपि यद्भक्तिमान् तातो यो मदनस्य यो दुरितः तं वेङ्कटेशं भजे। ऊर्ध्वौ हस्तौ यदीयौ सुररिपुदलने बिभ्रतौ शङ्खचक्रे सेव्यावह्नि स्वकीयावभिदधरो दक्षिणो यस्य पाणिः तावन्मात्रं भवाब्धिं गमयति भजतामूरुगो वामपाणिः। श्रीवत्साङ्कश्च लक्ष्मीर्यदुरशिलसतस्तं भजे वेङ्कटेशम् इति ध्यायन् वेङ्कटेशं श्रीवत्साङ्कं रमापतिम् वेङ्कटेशो विरूपाक्ष इत्यारभ्य जपेत्क्रमात्। स्तोत्रम् ॐ वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वसृट् विश्वसम्भर्ता विश्वप्राणो विराड्वपुः शेषाद्रिनिलयो शेषभक्तदुःखप्रणाशनः शेषस्तुत्यः शेषसायी विशेषज्ञो विभुस्वभूः। विष्णुर्जिष्णुश्च वद्विष्णुरुत्सहिष्णुः सहिष्णुकः भ्राजिष्णुश्च ग्रसिष्णुश्च वद्विष्णुश्च भरिष्णुकः कालयन्ता कालगोप्ता कालः कालान्तकोऽखिलः कालगम्यः कालकण्ठवन्द्यः कालकलेश्वरः शम्भुः स्वयम्भूरम्भोजनाभिस्तम्भितवारिधिः अम्भोधिनन्दिनी जानिः सोनाम्भोजपदप्रभः कम्बुग्रीवः शम्बरारिरूपः शम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बक्रियादिगः गुणवान् गुणगम्यश्च गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत् सर्वसुगुणो गुणभासकः
परेशः परमात्मा च परं ज्योतिः परागतिः परं पदं विदत्वा सा पारम्पर्यशुभप्रदः ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मसृड्ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यपरायणः सत्यव्रतार्थसन्तुष्टः सत्यरूपेरुषाङ्गवान् सोमकप्राणहारी चानीतां नायोऽग्निसञ्चरः देवासुरवरस्तुत्य पतन्मन्दरधारकः धन्वन्तरिक्तच्छपाङ्गः पयोनिधिविमन्थकः अमरामृतसन्धाता धृतसम्मोहिनी वपुः परमोहकमायावी रक्षः सन्दोहभञ्जनः हिरण्याक्षविदारी च यज्ञो यज्ञविभावनः यज्ञेयोर्वे समुद्धता लीला प्रोढप्रतापवान् दण्डकासुरविध्वंसे वक्रतंश्रुक्षमाधरः गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः करालवक्त्रः सोमार्कनेत्रः षड्गुणवैभवः श्वेतघोनीघूर्णितभ्रूर्घुर्घुरध्वनिविभ्रमः ध्राघीयान्नीलकेशे च जागृतम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदीधितिः ज्वालाकराळवदनो महोल्काकुलवीक्षणः सटानिर्भिन्नमेघौघो दंष्टारुप्याप्तदिक्ततः उच्छ्वासाकृष्टभूतेशो निःश्वासत्यक्तविश्वश्रुत् अन्तर्भ्रमज्जगद्गर्भोऽनन्तो ब्रह्मकपालकृत् उग्रो वीरो महाविष्णुज्वलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीमः शिरोमाली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरस्थलभिन्नकः सिंहमुखो नगः प्रह्लादवरदो धीमान् भक्तसङ्घः प्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्यः सिद्धसाध्यप्रपूजितः लक्ष्मीनृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः खड्गे खेटे महेश्वासी कपाली मुसलीहले पाशे शूली महाबाहुज्वरज्ञो रोगलुण्टकः मौञ्जेयुक्छात्रकोदण्डे कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्ठिकः अहीनशयनप्रेत आदितेयो नभो हरिः संवित्प्रियः सामवेद्यो बलिविश्वप्रतिष्ठितः बलिक्षालितपादाब्जो विन्द्याबलिविमानितः त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः धृतत्रिविक्रमस्वाङ्घ्रि नखभिन्नाण्डखत्परः पश्चातवाहिनी धारा पवित्रितजगत्त्रयः विधिसम्मानितः पुण्यो दैत्ययोद्धा जयोचितः सुरराज्यप्रदः शुक्रमदः कृत्सुगतीश्वरः जामदग्ध्यः कुठारे च कातवीर्यविदारणः रेणुकायाः शिरोहारे दुष्टक्षत्रियमर्दनः वच्चस्पीदानशीलश्च धनुष्मान् ब्रह्मवित्तमः अत्युदग्रः समग्रश्च न्युग्रोधो दुष्टनिग्रहः रविवंशसमुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रप्रियङ्करः ताटकारिः सुबाहुज्ञो बलातिबलमन्त्रवान् अहल्याशापविच्छेदे प्रविष्टजनकालयः स्वयंवरसभासंस्थ ईशचापप्रभञ्जनः जानकी परिणीता च जनकाधीशसंस्तुतः जमदग्नितनूजातयोद्धा योध्याधिपाग्रणीः पितृवाक्यप्रतिपालस्त्यक्तराज्यः स लक्ष्मणः ससीतश्चित्रकूटस्थो भरताहितराज्यकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यां विहारे च स्वधर्मपरिपोषकः विराधः अगस्त्यमुख्यमुनिसम्मानितः पुमान् इन्द्रचापधरः खड्गधरश्चाक्षयसायकः खरान्तको दूषणारिस्त्रिशिरस्तरिपुर्वृषः ततः शूर्पणखानासाच्छेता वल्कलधारकः जटावान् पर्णशालास्थो मारीचबलमर्थकः पक्षिरात्कुटसंवादो रवितेजा महाबलः शबर्यानीतफलभुः हनूमत्परितोषितः
सुग्रीवाभयदो दैत्यकायक्षेपणभासुरः सप्ततालसमुच्छेत्ता वालिभृत्कपि संवृतः वायुसूनुकृतासेवस्त्यक्तपम्पकुशासनः उदन्मत्तीरगः शूरो विभीषणवरप्रदः सेतुकृत्यैत्यः प्राप्तलङ्कोऽलङ्कारवान् स्वयम् अतिकायशिरश्चेत्ता कुम्भकर्णविभेदनः दशकण्ठशिरोध्वंसी जाम्बवत्प्रमुखावृतः जानकीशस्सुराध्यक्षः साकेतेशः पुरातनः पुण्यश्लोको वेदवेद्यः स्वामी तीर्थनिवासकः लक्ष्मीसरः केळिलोलो लक्ष्मीशो लोकरक्षकः देवकी गर्भसम्भूतो यशोदेक्षणलालितः वसुदेवकृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुजः कोमलाङ्गो गदावान्नीलकुन्तलः पूतना प्राणसंहत्ता तृणावर्तविनाशनः गर्गारोपितनामाङ्को वासुदेवोऽभ्यधोक्षजः गोपिकास्तन्यपायी च बलभद्रानुजोच्युतः वैयाघ्रणखभूषश्च वत्सजिग्वत्सवर्धनः क्षीरसारासनरतो दधिपाण्डप्रमर्दनः नवनीता प्रहत्ता च नीलनीरदभासुरः अभीरतृष्णदौर्जन्यो नीलपद्मनिभाननः मातृदर्शितविश्वास्य उलूखलनिबन्धनः नलगोबरशापान्तो गोधूलिच्चुरिताङ्गकः गोसंघरक्षकस्वेशो वृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदमहानिलः महाजगरचण्डाग्निः शकटप्राणकण्टकः इन्द्रसेव्यः पुण्यगात्रः खरचिच्चण्डदेरितिः तालपक्वफलासी च कालीयफणिदर्पः नागपत्नीस्तुतिप्रीतः प्रलम्बासुरखण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचेलचोरः पाथो लीलाविशारदः वंशगानप्रवीणश्च गोपीहस्ताम्बुजार्चितः मुनिपत्न्याहृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्धत्ता सन्त्रन्दनतमोपहः सदुद्यानविलासी च रासक्रीडापरायणः वरुणाभ्यर्चितो गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुतिसम्प्रीतः कुब्जा यौवनदायकः मुष्टिकोरप्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्य कंसग्रीवानिकृन्तनः उग्रसेनप्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमिखलद्वेषी मुजुकुन्दवरप्रदः सार्वसेवितयुद्धश्च राजस्मयनिवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः प्रद्युम्नजनककामी प्रद्युम्नो द्वारकाधिपः मन्याहत्ता महामायो जाम्बवत्कृतसङ्गरः जाम्बूनदाम्बरधरो गम्यो जाम्बवती विभुः कालिन्दे प्रथिता रामकेलिर्गुञ्जावतंसतः मन्दारसुमनो भास्वान् शचीसाभीष्टदायकः सत्राजिन्मानसोल्लासी सत्याजानिः स्वभावः शतधन्वहरसिद्धः पाण्डवप्रियकोत्सवः भद्रप्रियः सुभद्राया भ्राता नाग्नाचिति विभुः किरीटकुण्डलधरः कल्पपल्लवलालितः भस्मी प्रणयभाषावान् मित्रविन्दाधिपोभयः स्वमोद्दिकेलिसम्प्रीतो लक्ष्मणोदारमानसः प्राग्ज्योतिषाधिपध्वंसी तत्सैन्यान्तकरो मृतः भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः बहुरामाकृताह्लादो गन्धमाल्यानुलेपनः नारदातृष्टचरितो देवेशो विश्वराड्गुरुः बाणबाहुविदारश्च तापज्वरविनाशकः कुशोद्धर्षयिता व्यक्तः शिववाक्तुष्टमानसः महेशज्वरसंस्तुत्य शीतज्वरभयान्तकः मृगराजोद्धारकश्च पौण्ड्रकादिवधूद्यतः विविधारिच्छलोद्विग्नब्राह्मणेषु दयापरः जरासन्धबलद्वेषी केशिदैत्यभयङ्करः
चक्रे चैत्यान्तकः सभ्यो राजबन्धविमोचकः राजसूयः विभोक्ता स्निग्धाङ्गसुभलक्षणः धानाभक्षणसम्प्रीतः कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवस्यो भीमपूज्यो दयानिधिः दन्तवक्त्रशिरश्चेत्ता कृष्णः कृष्णासखस्वराट् वैजयन्ती प्रमोदी च बर्हिबर्हविभूषणः पार्थकौरवसंधारकारी दुःशासनान्तकः बुद्धो विशुद्धः सर्वज्ञः क्रतुहिंसाविनिन्दकः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममश्च निराभासो निरामयः जगन्मोहकधर्मे च दिग्वस्त्रो दिक्पतीश्वरः कल्पेम्लेच्छप्रहर्ता च दुष्टनिग्रहकारकः धर्मप्रतिष्ठाकारी च चातुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृत्युगभासकः कामारिकामकारी च निष्कामः कामिताधगः भर्गो वरेण्यः सवितुः साङ्गी वैकुण्ठमन्दिरः हयग्रीवः कैटभारि ब्राह्मण्यो गजरक्षकः सर्वसंशयविच्छेत्ता सर्वभक्तसमुत्सुकः कपटी कामहारी च कलाकाष्ठा स्मृतिधृतिः अनादिरप्रमेयौ च प्रधानः सन्निरूपकः निर्लेपो निःस्पृहो सङ्गो निर्भयो नीतिपारगः निष्क्रेष्यो निष्क्रियः शान्तो निष्प्रपञ्चो निधिर्नयः कर्म्यकर्मी विकर्मी च कर्मेप्स्युः कर्मभावनः कर्माङ्गः कर्मविन्यासो महाकर्मी महाप्रति कर्मभुक् कर्मफलदः कर्मेशः कर्मनिग्रहः नरो नारायणो दान्तः कपिलः कामदः शुचिः तप्ता जप्ता क्षमालावान् दन्ता नेतालयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टा वेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धावान् सत्यधिः शुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत्परमन्त्रः मन्त्रभृन्मन्त्रफलदो मन्त्रेशो मन्त्रविग्रहः मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधिस्थिरविज्ञानस्थिरप्रज्ञस्थिरासनः स्थिरयोगस्थिराधारस्थिरमार्गस्थिरागमः निःश्रेयसो निरीहोऽग्निर्निरवध्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः अनन्तोऽनन्तबाहुरुरनन्ताङ्घ्रिरनन्तदृक् अनन्तवक्त्रोऽनन्ताङ्गोऽनन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो ह्यूर्ध्वमूर्धोऽध्वशाखकः ऊर्ध्वरक्षे च ह्यूर्ध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृति महानणीयन् गरिमा सुषमा चित्रमालिकः नभस्रुग्नभसो ज्योतिर्नभस्वान्निर्नभानभः अभुर्विभुः प्रभुः शम्भुर्महीयान् भूर्भुवाकृतिः महानन्दो महाशूरो महोराशिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रतः सत्यपरः सत्यसन्धः सताङ्गतिः सत्येशः सत्यसङ्कल्पः सत्यचारित्रलक्षणः अन्तश्चरो ह्यन्तरात्मा परमात्मा चिदात्मकः रोचनो रोचमानश्च साक्षी सौरिज्जनातनः मुकुन्दो नन्दनिष्पन्दः स्वर्णबिन्दुः पुरन्दरः अरिन्दमः समन्दश्च कुन्दमन्दारहासवान् स्यन्दनारूढचन्दाङ्गो ह्यानन्दीनन्दनन्दनः अनसूयानन्दनो त्रिनेत्रानन्दः सुनन्दवान् शङ्खवान् पङ्कजकरः कुङ्कुमाङ्को जयाङ्कुशः अम्भोजमकरन्दाढ्यो निष्पङ्को गरुपङ्किलः इन्द्रश्चन्द्ररथश्चन्द्रोतिचन्द्रश्चन्द्रभासकः उपेन्द्र इन्द्रराजश्च वागीन्द्रश्चन्द्रलोचनः प्रत्यक्पराक्परं धाम परमार्थः परात्परः अपारवाक्पारगामी पारवारः परावरः सहस्वानर्थदाता च सहनः साहसी जयी तेजस्वी वायुविशिखी तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्गकलापवान्
अम्भोधिसायी भगवान् सर्वज्ञः सामपारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीरो महातुष्टिर्महापुष्टिर्महागुणः महादेवो महाबाहुर्महाधर्मो महेश्वरः समीपगो दूरगामी स्वर्गमार्गनिरर्गलः नगो नगधरो नागो नागेशो नागपालकः हिरण्मयस्वर्णरेता हिरण्याचिर्हिरण्यदः गुणगण्यः शरण्यश्च पुण्यकीर्तिः पुराणगः जन्यमृच्छन्यसन्नद्धो दिव्यपञ्चायुधो वशी दौर्जन्यभङ्गः पज्जन्यः सौजन्यनिलयोलयः जलन्धरान्तको भस्मदैत्यनाशी महामनाः श्रेष्ठस्रविष्ठो द्राघिष्ठो गरिष्ठो गरुडध्वजः ज्येष्ठो दृढिष्ठो वर्षिष्ठो द्रागी प्रणवपणि सम्प्रदायकरस्वामी सुरेशो माधवो मधुः निर्निमेषो विधिर्वेधा बलवान् जीवनं बली स्मर्ता श्रोता विकर्ता च ध्याता नेता समो समः होता पोता महावक्ता रन्ता मन्ता खलान्तकः दाता ग्राहयिता माता नियन्तानन्तवैभवः गोप्ता गोपयिता हन्ता धर्मजागरिताधवः कर्ता क्षेत्रकरक्षेत्रप्रदक्षेत्रज्ञात्मवित् क्षेत्री क्षेत्रहर क्षेत्रप्रिय क्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तिदो युक्तिदायकः शक्तियुग्मुक्तिकस्रक्ति सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधनविमानितः रत्नाकरो रत्नरोचि रत्नगर्भाश्रयः शुचिः रत्नसानुनिधिर्मौळिरत्नभारत्नकङ्कणः अन्तर्लक्ष्योऽन्तरभ्यासी चान्तर्येयोदितासनः अन्तरङ्गोदयावांशह्यन्तर्मायो महाणवः सरससिद्धरसिकसिद्धिः साध्यः सदा गतिः आयुप्रदो महायुष्मानच्चिष्मानोषधीपतिः अष्टशीरष्टभागोष्टककुव्याप्तयशोवृति अष्टापदः सुवर्णाभो ह्यष्टमूर्तिस्त्रिमूर्तिमान् अस्वप्नस्वप्नगस्वप्नः सुस्वप्नफलदायकः दुःस्वप्नध्वंसकोद्वस्तदुर्निमित्तः शिवङ्करः सुवर्णवर्णः सम्भाव्यो वर्णितो वर्णिसम्मुखः सुवर्णमुखरीतिरशिवख्यातपदाम्बुजः दाक्षायणीव च स्तुष्टो दुर्वासो दृष्टिगोचरः अम्बरीशव्रतप्रीतो महाकृत्तिविभञ्जनः महाभिचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामः श्रीमन्त्रभावितः हेमाम्बुजसरस्नायी श्रीमनोभाविताकृतिः श्रीप्रदत्ताम्बुजस्रग्वी श्रीकेळि श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मीनायकश्च चतुर्भुजः सन्तृप्तस्तर्पितस्तीर्थस्नातृः सौख्यप्रदर्शकः अगस्त्यस्तुतिसम्पृष्टो दर्शिताव्यक्तभावनः कपिलाचित्कपिलवान् सुस्नाताघविपाटनः वृषा कपिस्वामी मनोन्तस्थितविग्रहः वह्निप्रियोत्थसम्भाव्यो जनलोकविधायकः वह्निप्रभो वह्नितेजा शुभाभीष्टप्रदो यमी वारुणक्षेत्रनिलयो वरुणो वारुणाचितः वायुस्थानकृतावासो वायुगो वायुसंहृतः यमान्तकोऽभिजननो यमलोकनिवारणः यमिनामग्रगण्यश्च संयमीयमभावितः इन्द्रो ज्ञानसमीपस्थः इन्द्रदृग्विषयप्रभुः यक्षरात्सरसीवासो यक्षय्यनिधिकोशकृत् स्वामितीर्थकृतावासः स्वामिध्येयो ह्यधोक्षजः वराहाद्यष्टतीर्थाभिसेविताङ्घ्रिसरोरुरः पाण्डुतीर्थाभिषिक्ताङ्गो युधिष्ठिरवरप्रदः भीमान्तःकरुणारूढः श्वेतवाहनसख्यवान् नकुलाभयदो मात्री सह देवाभिवन्दितः तृष्णाशपथसन्धाता कुन्ती स्तुतिरतोदनी नारदादिमुनिस्तुत्यो नित्यकर्मपरायणः दर्शिताव्यक्तरूपश्च वीणानादप्रमोदितः षट्कोटितीर्थचर्यावान् देवतीर्थकृताश्रमः
बिल्वामलजलस्नायी सर्वसत्यम्बुसेवितः तुम्बुरोदकसंस्पर्शजनचित्ततमोपहः मत्स्यवामनकूर्मादितीर्थराजः पुराणभृत् चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः रामतीर्थविहारे च बलभद्रप्रतिष्ठितः जामदग्निसरस्तीर्थजलसेचनतर्पितः पापापहारिकीलालसुस्नातार्थविनाशनः नभो गङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान् कुमारधारातीर्थस्थो वटुदेशः सुमेखलः वृद्धस्य सुकुमारत्वप्रदः सौन्दर्यवान् सुखी प्रियं वदो महाकुक्षिरिक्ष्वाकुकुलनन्दनः नीलगोक्षीरधारा पूर्वराहाचलनायकः भरद्वाजप्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयकराचितः अञ्जनाद्रिनिवासश्च मुञ्जकेशः पुरन्दरः किन्नरद्वयसम्बन्धिबन्धमोक्षप्रदायकः वैखानसमखारम्भो वृषज्ञेयो वृषाचलः वृषकायप्रभेत्ता च क्रीडनाचारसम्भ्रमः सौवत्सलेयविन्यस्तराजो नारायणप्रियः दुर्मेधो भञ्जकः प्राज्ञो ब्रह्मोत्सवमहोत्सुकः भद्रासुरशिरश्चेत्ता भद्रक्षेत्री सुभद्रवान् मृगयाक्षीरसन्नाहः शङ्कराजन्यतुष्टिदः स्थाणुस्थो वैनतेयाङ्गभावितो शरीरवान् भोगेन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्राट्गच्छता भास्वद्विमानान्तस्थितो गुणी विश्वक्सेनकृतस्तोत्रः सनन्दनवरीवृतः जाह्नव्याधिनदीसेव्यः सुरेशाद्यभिवन्दितः सुराङ्गनानृत्यपरो गन्धर्वोत्कायनप्रियः रागेन्दुसङ्कासनखः कोमलाङ्घ्रिसरोरुहः कच्छपप्रपदकुन्दगुल्फकः स्वच्छकर्पूरः मेदुरस्वर्णवस्त्राढ्यकटिदेशस्थमेखलः मेदुरस्वर्णवस्त्राढ्यकटिदेशस्थमेखलः प्रोल्लसच्छुरिकाभास्वत्कटिदेशः शुभङ्करः अनन्तपद्मजस्थाननाभिर्मौक्तिकमालिकः मन्दारचाम्पेयमाली रत्नाभरणसम्भृतः लम्बयज्ञोपवीते च चन्द्रश्रीखण्डलेपवान् वरदोभयदश्चक्रे शङ्खे कौस्तुभदीप्तिमान् श्रीवत्साङ्कितवक्षस्को लक्ष्मी संश्रितहृत्तटः नीलोत्पलनिभाकारः श्रोणाम्भोजसमाननः कोटिमन्मथलावण्यश्चन्द्रिकास्मितपूरितः सुधा स्वच्छोध्वपुण्ड्रश्च कस्तूरितिलकाञ्चितः पुण्डरीकेक्षणस्वच्छो मौलिशोभाविराजितः पद्मस्थः पद्मनाभश्च सोममण्डलगोभूतः वह्निमण्डलगः सूर्यः सूर्यमण्डलसंस्थितः श्रीपते भूमिजानिश्च विमलाद्यभिसंवृतः जगत्कुटुम्बजनितारक्षकः कामितप्रदः अवस्थात्रययन्ता च विश्वतेजस्वरूपवान् ज्ञप्तिज्ञेयो ज्ञानगम्यो ज्ञानातीतः सुरादिगः ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः वेङ्कटाद्रिगदाधर ॐ नम इति। एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतम् नाम्नां सहस्रं संश्राव्यं पवित्रं पुण्यवर्धनं श्रवणात् सर्वदोषज्ञं रोगज्ञं मृत्युनाशनं दारिद्र्यभेदनं धर्म्यं सर्वैश्वर्यफलप्रदं कालाहिविषविच्छेदिजरापस्मारभञ्जनं ब्रह्मराक्षसकूष्माण्डभेतालभयभञ्जनं विद्याभिलाषे विद्यावान् धनार्थी धनवान् भवेत् अनन्तकल्पजीवी स्यादायुष्कामो महायशाः पुत्रार्थे सुगुणान् पुत्रान् लभेतायुष्मतस्ततः सङ्ग्रामे शत्रुविजये सभायां प्रतिवादिजित् दिव्यैर्नामभिरेभिस्तु तुलसीपूजनात् सत्कृत् वैकुण्ठवासे भगवत्सत्कृशो विष्णुसन्निधौ कल्हारपूजनान्मासाद्वितीय इव यक्षराट् नीलोत्पलार्चनात् सर्वराजपूज्यः सदा भवेत् हृत्संस्थितैर्नामभिस्तु भयादृग्विषयो हरिः वाञ्छितार्थं तदा दत्त्वा वैकुण्ठं च प्रयच्छति
त्रिसन्ध्यं योजपे नित्यं सम्पूज्य विधिना विभुम् त्रिवारं पञ्चवारं वा प्रत्यहं क्रमसोऽयमे मासादलक्ष्मीनासस्याद्विमासात् स्यान् नरेन्द्रत त्रिमासान् महदैश्वर्यं ततः सम्भाषणं भवेत् मासं पठन्न्यूनकर्म पूर्तिं च समवाप्नुयात् मार्गभ्रष्टश्च सन्मार्गं गतस्वस्वं स्वकीयकम् चाञ्चल्यचित्तो चाञ्चल्यं मनस्वास्थ्यं च गच्छति आयुरारोग्यमैश्वर्यं ज्ञानं मोक्षं च विन्दति सर्वान् कामान् वाप्नोति शाश्वतं च पदं तथा सत्यं सत्यं पुनः सत्यं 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 न संशयः। इति श्रीब्रह्माण्डपुराणे वसिष्ठनारदसंवादे श्रीवेङ्कटाचलमाहात्म्ये श्रीवेङ्कटेशसहस्रनामस्तोत्रं समाप्तम्।